ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवन्तो ष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते आत्मनेपदप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 18 पाठः गतपाठः प्रवृत्तः। अस्मिन् 18 पाठे अस्माभिः विगतपाठे आरब्धस्य णेरणौ यत्कर्मणौ चेत्सकर्तानाध्याने इत्येतस्य सूत्रस्य अर्थः दृष्टः। अत्र 4 अवान्तरवाक्यानि भवन्ति समग्रेपि सूत्रार्थे। तत्र ण्यन्तात् आत्मनेपदं स्यात् इति एकं वाक्यम्, अणौ या क्रिया सैव चेत् ण्यन्तेन उच्येत इति द्वितीयं वाक्यम्, अणौ यत्कर्मकारकं सः चेत् अणौ कर्ता स्यात् इति तृतीयं वाक्यं, न तु आध्याने इति च चतुर्थं वाक्यम् अत्र भवति इति वाक्यचतुष्टयोपेतः सूत्रार्थः अत्र अयम् अस्माभिः दृष्टः। ततः मूले केचन विशिष्टाः विचाराः, सैद्धान्तिकाः विचाराः, एतत् सूत्रविषयकाः अपि अस्माभिः पठिताः। नाम इदं सूत्रं किमर्थम् अपेक्षितम्, अस्य सूत्रस्य का तत्र आवश्यकता वर्तते इति, किं नाम अन्यैः सूत्रैः स्वरितं यतः कर्तृभिप्राये इति वा अथवा अणावकर्मकात् चित्तवत्कर्तृकात् इत्यादिभिः सूत्रैः तत्र एतेन सूत्रेण विधीयमानं कार्यं किन्न शक्येत इति पूर्वपक्षान् उपस्थाप्य तेषां पूर्वपक्षाणां सर्वेषामपि निरासः अस्माभिः क्रियमाणः कृतः ग्रन्थकारेण सह उक्तः। तत्र मूले उक्तं यत् णिचश्च इति सिद्धे अकर्तृभिप्रायार्थमिदं सूत्रं भवति। अपि च कर्तृभिप्राये तु विभाषोपपदेन प्रतीयमाने इति विकल्पे अणावकर्मकात् चित्तवत्कर्तृकात् इति परस्मैपदे च परत्वात् प्राप्ते पूर्वविप्रतिषेधेन इदमेव इष्यते इति तत्र उक्तं। ततः च अनन्तरं तत्र विशिष्टः विषयः मध्ये आरब्धः। नाम कर्मवत् कर्मणा तुल्यक्रियः किम् अनेनैव सूत्रेण प्रकृतसूत्रस्यापि स्पष्टता सूत्रस्य गतार्थता स्यात् इति तत्र आदौ शङ्कितं, परन्तु न तथा भवति। यतः प्रकृते कर्तृस्थभावकाः कर्तृस्थक्रियाः च धातवः ये सन्ति ते धातवः एव अत्र उदाहरणभूताः अथवा तादृशाः धातवः एव अत्र गृह्यन्ते। किञ्च कर्मवत् कर्मणा तुल्यक्रियः इत्यत्र तु कर्मस्थभावकाः कर्मस्थक्रियाश्च उदाहरणभूताः भवन्ति इति तत्र उक्तम्। अतः तत्र किन्नाम कर्मस्थभावकत्वं किन्नाम च कर्तृस्थक्रियात्वम् इति तत्र व्याख्यात्रा अस्माकं कृते सुष्ठुतया बोधितम्। एवं बोधयित्वा ग्रन्थकारः अधुना तत्र अस्य सूत्रस्य किम् उदाहरणं भवति तद् उदाहरणं बोधयितुकामः वर्तते। तद् उदाहरणम् आदाय अस्माभिः अधुना अग्रे पठनीयं वर्तते। एतावता अतीव आधारभूताः सिद्धान्ताः अस्य सूत्रस्य सोदाहरणम् अवगमनाय अपेक्षिताः ये भवन्ति ते अस्माभिः पठिताः, ग्रन्थे लक्षिताः। किञ्च तत्र
क्रियं कर्तृस्थक्रियं धातुम् आदाय अस्माभिः आरोहयते हस्ति स्वयमेव इति एकं सरलम् उदाहरणं सारल्येन अवगमनाय पूर्वमेव उपस्थापितं। तद्यद्यपि मूले आगमिष्यति, अनुपदमेव तद् अस्माभिः पठिष्यते, तथापि बुद्धौ सरलतया विषयः प्रविष्टः भवतु। आम्, एतेन सूत्रेण एवं क्रियते। अत्र 4 वाक्यानि वर्तन्ते। एवं सरलम् उदाहरणमादाय अनेन सूत्रेण क्रियमाणं कार्यम् अस्माभिः इत्थम् अवगन्तुं शक्यते इति तत् मूले अनुक्तमपि प्रथमतया मूले अनुक्तमपि अस्माभिः सौकर्यार्थं प्रथमतया तद् प्रतिपादितम् अस्तु। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः अस्माभिः सकृत्पठ्यन्ते। तत्र कर्तृस्थभावकाः कर्तृस्थक्रियाश्चोदाहरणम् इति यदुक्तं तत्सम्बद्धं पक्षं व्याख्याता यतः आरब्धवान् तस्य च समाधानं गतपाठे यदुक्तवान् तद् एकवारं पठित्वैव अग्रे गच्छामः। तत्र ननु दर्शनविषयो भवतीत्यर्थे दर्शयते भव इत्यत्र वस्तुतः दर्शनकर्मीभूतस्य एव भवस्य कर्तृत्वविवक्षायां तस्य कर्मवत्कर्मणा तुल्यक्रियः इति कर्मवद्भावात् भावकर्मणोः इत्यात्मनेपदसिद्धेः णेरणौ इति सूत्रं व्यर्थम् इत्यत आह कर्तृस्थेति मूले उक्तं कर्तृस्थभावकाः कर्तृस्थक्रियाश्चोदाहरणम् इति। ततः उक्तं कर्तृस्थव्याख्यात्र एतत् सरलीकृत्य सर्वमपि बोधितं। कर्तृस्थो भावो येषान्ते कर्तृस्थभावकाः कर्तृस्था क्रिया येषान्ते कर्तृस्थक्रियाः एवं विधाः धातवः इह सूत्रे उदाहरणत्वेन स्वीक्रियन्ते आत्मनेपदविधानाय। अग्रे उक्तं कर्मवत्कर्मणा इत्यस्य तु कर्मस्थभावकाः कर्मस्थक्रियाश्चोदाहरणमिति प्रकृतसूत्रे कर्मवत्कर्मणा तुल्यक्रियः इति सूत्रे च भाष्ये स्पष्टम्। अतो विषयभेदात् कर्मवत्कर्मणा तुल्यक्रियः इति णेरणौ यत्कर्मणौ चेत् सकर्तानाध्याने इत्यस्य न गतार्थता इति भावः। अपरिस्पन्दनसाधनसाध्यो धात्वर्थः भावः यथा दर्शनश्रवणादिः, सपरिस्पन्दनसाधनसाध्यः धात्वर्थः क्रिया यथा पाकादिः इति एतावत्पर्यन्तम् अस्माभिः गते पाठे पठितम्। एतद्विचारसम्बद्धा एव काचित् अग्रे एका पङ्क्तिः इतोपि पठनीया वर्तते। यद्यपि परम्परया सम्बद्धाः पङ्क्तयः तु अन्याः अपि अग्रे बह्व्यः पठनीयाः वर्तन्ते। तन्नाम समग्रं विवेचनम् अत्र इतोपि विस्तरेण भविष्यति। तथापि तत्र कर्तृस्थभावकाः कर्तृस्थक्रियाश्च धातवः उदाहरणं भवन्ति इति यदुक्तं तत्पङ्क्तिसम्बद्धम् ईषद्विवरणम् इतोपि पठनीयं वर्तते। ततः परम् उदाहरणे प्रवेशः अचिरेण नाम कौमुदीग्रन्थे प्रदत्ते उदाहरणे अस्मत्प्रवेशः अचिरेण एव तत्र सेत्स्यति। समीचीनम् इति एतावान् विचारः अस्माकं क्रमे आत्मनेपदप्रकरणस्यास्य 18 गते पाठे प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे तिङन्ते आत्मनेपदप्रकरणस्यास्य 19 पाठः तत्र आरब्धो भवति। तत्र व्याख्यातारम् अनुसरामः। कथयति यद्यपि दर्शने चक्षुः उन्मीलनादिरूपं स्पन्दनम् अस्ति। चक्षुरुन्मीलनं नाम चक्षुषः उन्मीलनादिरूपं स्पन्दनं भवति दर्शने। यतः पूर्वम् उक्तं खलु किम् अपरिस्पन्दनसाधनसाध्यनम् अपरिस्पन्दनाख्येन साधनेन साध्यः यः धात्वर्थः सः भावः भवति। यथा दर्शनं श्रवणं
परन्तु चक्षुरुन्मीलनादि नाम तत्र तत्र उदाहरणमुक्तं खलु, यथा दर्शनश्रवणादि, तर्हि चक्षुरुन्मीलने सति तत्र नेत्रे किञ्चन परिस्पन्दनं जायते खलु, तदेव कथयति चक्षुरुन्मीलनादिरूपं स्पन्दनं, तथापि तद्भिन्नहस्तपादादिचेष्टा एव अत्र स्पन्दनम् अविरोधः। नाम प्रकृते एतादृशधात्वर्थपरिगणने अथवा एतादृशधात्वर्थपरिभाषायां तत्र स्पन्दनं नाम हस्तभिन्न नाम चक्षुर्भिन्नहस्तपादादिचेष्टा, नाम चक्षुषः अपेक्षया भिन्नानि यानि गात्राणि सन्ति, हस्तः पादः, तेषां चेष्टा नाम सा चेष्टा अथवा सः चेष्टाविशेष एव अत्र स्पन्दनं भवति इति कृत्वा अविरोधः नाम इति लक्षणस्य अविरोधः न भवति। लक्षणं नाम किम्? अपरिस्पन्दनसाधनसाध्यः धात्वर्थः भावः इति यदुक्तं तस्मिन् लक्षणे इति भावः। समीचीनम्। आम्, तर्हि इदानीं ग्रन्थकारः एकम् उदाहरणं कर्तृस्थभावकम् उदाहरिष्यति, ततः परं कर्तृस्थक्रियम् उदाहरणं आरोहयते हस्ती इति अग्रे उदाहरिष्यति। अतः इदानीं वयं ग्रन्थक्रमं पुरस्कृत्य आदौ तावत् तत्र कर्तृस्थभावकम् अत्र धातुम् आदाय उदाहरणं पश्यामः। तत्र मित्राणि उदाहरणं यद्यपि नाम सूत्रस्य उदाहरणं यद्यपि भवति दर्शयते भवः इति, परन्तु तत्र चतस्रः अवस्थाः अथवा चतस्रः कक्ष्याः भवन्ति। नाम चतुर्भिः घट्टैः अस्मान् उदाहरणं क्रमशः बोधयिष्यति ग्रन्थकारः। अतः एकम् एकम् अपि तत्र सोपानं वयं बुद्धौ स्थापयन्तः अग्रे गच्छामः। कर्तृस्थभावकम् उदाहरति। पश्यन्ति भवं भक्ताः इति मूले पश्यन्तु। तथा हि इत्युक्त्वा तदनन्तरं पश्यन्ति भवं भक्ताः, भवः नाम ईश्वरः शङ्करः, सम्यक् सर्वव्यापी परमात्मा। अस्तु, व्याख्याता अग्रे कथयति सकर्मकेषु धातुषु फलव्यापारयोः धातुर्वर्तते। एवं खलु पूर्वमपि अस्माभिः कारकेषु एषः विचारः कृतः। फलव्यापारयोर्धातुः आश्रये तिङस्मृताः फले प्रधानं व्यापारस्तिङर्थस्तु विशेषणम्। अस्याः सर्वस्याः अपि कारिकायाः तु व्याख्यानं कर्तुम् अहम् अधुना न गच्छामि, परन्तु धातोः अर्थद्वयं फलं व्यापारः, फलाश्रयः कर्म, व्यापाराश्रयश्च कर्ता इति अस्माभिः पूर्वं पठितम् अस्ति, श्रुतम् अस्ति। अस्तु, कथयति सकर्मकेषु धातुषु फलव्यापारयोः धातुः वर्तते, अर्थात् फलव्यापारयोः अर्थयोः धातुः भवति। अर्थात् धातोः फलं व्यापारश्च इति अर्थः भवति, परन्तु सकर्मकेभ्यः धातुभ्यः सकर्मकेषु धातुषु इदमुच्यते इति भावः। सम्यक् उदाहरति। अपि च यदुदाहरणमारब्धं वर्तते तत्र सम्बन्धः वर्तते। अतः आरब्धस्य उदाहरणस्य तत्र कर्तृस्थभावकम् उदाहरणम्, अर्थात् कर्तृस्थभावकः धातुः तत्र भवति दृश इति, तद् उच्यमानं वर्तते। अपि च कर्तृस्थभावकः नाम कर्तृस्थः भावः, येषां ते कर्तृस्थभावकाः इत्युक्तं खलु। अपि च तत्र अपरिस्पन्दनसाध्यः साधनसाध्यः धात्वर्थः भावः इत्यपि उक्तं। तत्सर्वमपि पूर्वं यानि यानि लक्षणानि पठितानि सन्ति तानि बुद्धौ स्थापयामः। कस्य लक्षणस्य क्व कथं सम्बन्धः अस्ति इति सर्वं बुद्धौ स्थापयन्तः अग्रे गच्छामः। कथयति यथा पचेः विक्लित्यनुकूलो व्यापारः। एवं खलु पचधातोः विक्लित्यनुकूलः नाम विक्लित्यजनकः, नाम विक्लित्तिर्नाम तदेव तण्डुलात्
ओदनस्य जायमानत्वे अथवा जायमाने सति तत्र मृदुत्वगुणविशेषः यः भवति सा विक्लित्तिः इत्युच्यते। अस्तु, कथयति पचेः विक्लित्यनुकूलः नाम विक्लित्तिजनकः व्यापारः, व्यापारः नाम क्रिया, तत्र विक्लित्तिः फलं तदनुकूलः अधिश्रयणादिर्व्यापारः नाम तज्जनकः, अनुकूलः नाम तज्जनकः, तां विक्लित्तिम् उत्पादयति यः सः कः, अधिश्रयणादिव्यापारः। अधिश्रयणं नाम तस्य चुल्यां स्थापनं, तस्य उष्णीकरणं, जलस्थापनम् इत्यादिकं, काष्ठसंयोजनम् इत्यादिकं सर्वं कथयति। धातुपात्तव्यापाराश्रयः कर्ता, धातूना गृहीतः यः व्यापारः अथवा उपात्तः यः व्यापारः तदाश्रयः कर्ता देवदत्तादिः भवति। सम्यक्। अग्रे व्यापारव्यधिकरणधातुपात्तफलाश्रयभूतं कर्म, फलाश्रयः कर्म भवति इति अस्माभिः पूर्वं पठितं वर्तते। व्यापारव्यधिकरणधातुपात्त नाम व्यापारापेक्षया अन्यः अर्थः यः धातुना गृह्यते तत् फलं, तस्य फलस्य आश्रयं भवति कर्म इति कथयति। यथा तण्डुलान् पचति इत्यत्र विक्लित्याश्रयास्तण्डुलाः इति स्थितिः। सम्यक्। प्रकृते च नाम प्रकृते पश्यन्ति भवं भक्ताः इत्यत्र दृशेः चाक्षुषज्ञानानुकूलव्यापारार्थकत्वे, दृशधातोः कः अर्थः? चाक्षुषज्ञानं नाम चक्षुषः इदम् अथवा चक्षुषा सम्बद्धं यज्ञानं तत् चाक्षुषं, चाक्षुषज्ञानानुकूल नाम चाक्षुषज्ञानजनकव्यापारार्थकत्वे सकर्मकत्वानुपपत्तिः नाम सकर्मकत्वस्य अनुपपत्तिः जायते। पश्यन्ति भवं भक्ताः इत्यत्र कथयति। एवं खलु नाम चाक्षुषज्ञानानुकूल व्यापारार्थकत्वं वर्तते, अतः सकर्मकत्वस्य अनुपपत्तिः, सकर्मकत्वस्य उपपत्तिर्न भवति, अनुपपत्तिः कथयति। कुतः इति कथयति। फलस्य चाक्षुषज्ञानस्य, फलं किं? चाक्षुषज्ञानं, तदनुकूलप्रयत्नादेश्च समानाधिकरणत्वात् नाम तदनुकूलप्रयत्नादिः यः वर्तते तस्य समानाधिकरणत्वं वर्तते। अतः कथयति। अतः दृशेः चाक्षुषज्ञानविषयत्वापत्ति अनुकूलव्यापारः अर्थः। अतः आहत्य अत्र दृशधातोः कः अर्थः? चाक्षुषज्ञानविषयत्वापत्तिः, चाक्षुषज्ञानविषयः यः वर्तते तदगतं चाक्षुषज्ञानविषयत्वं यद् वर्तते तस्य आप्तिः नाम प्राप्तिः, चाक्षुषज्ञानविषयत्वापत्तिः तज्जनकत्वं, तज्जनकः व्यापारः इति अर्थो भवति। सम्यक् कथयति। तत्र ज्ञानविषयत्वापत्तिः फलं नाम ज्ञानविषयत्वस्य आपत्तिः प्राप्तिः फलं भवति। तदनुकूलः प्रयत्नादिव्यापारः देवदत्तनिष्ठः वर्तते। प्रकृते देवदत्तस्थाने भक्ताः इति द्रष्टव्याः। एवं खलु पश्यन्ति भवं भक्ताः इति। एवञ्च प्रयत्नादिव्यापारव्यधिकरणचाक्षुषज्ञानविषयत्वरूपफलाश्रयः घटादिः कर्म युज्यते तदेतदाह चाक्षुषज्ञानविषयं कुर्वन्तीत्यर्थ इति। एवं खलु तत्र पश्यन्ति भवं भक्ताः कोऽर्थः? चाक्षुषज्ञानविषयं कुर्वन्तीत्यर्थः। नाम चक्षुषा भवस्य ज्ञानं प्राप्नुवन्ति इति अत्र वाक्यस्य अर्थः अवगन्तव्यः। सम्यक्। नाम प्रकृते चाक्षुषज्ञानविषयत्व अपादानानुकूल चाक्षुषज्ञानविषयत्व आपादन अनुकूलव्यापारः दृशधातोः अर्थः भवति इत्युच्यते।
तत्र मूले यदुक्तं खलु व्याख्यायां यदुक्तं प्रकृते च दृशेश्चाक्षुषज्ञानानुकूलव्यापारार्थकत्वे सकर्मकत्वानुपपत्तिः नाम सकर्मकत्वस्य अनुपपत्तिः भवति इति। अनुपपत्तिः कथम् इति किञ्चित् चिन्तनीयमत्र। तदनन्तरम् उक्तवान् फलस्य चाक्षुषज्ञानस्य तदनुकूलप्रयत्नादेश्च समानाधिकरणत्वात् अतः दृशेः चाक्षुषज्ञानविषयत्वापत्त्यनुकूलव्यापारः अर्थः। तत्र ज्ञानविषयत्वापत्तिः फलं नाम ज्ञानविषयत्वापत्तिरेव अत्र फलं भवति। तदनुकूलः व्यापारो देवदत्तनिष्ठः एवञ्च प्रयत्नादिव्यापारव्यधिकरणचाक्षुषज्ञानविषयत्वरूपफलाश्रयः घटादिः कर्म युज्यते तदेतदाह चाक्षुषज्ञानविषयं कुर्वन्ति इत्यर्थः। नाम सामान्येन मूले पश्यामः चेत् पश्यन्ति भवं भक्ताः तर्हि दृशधातोः कर्म भवः भवति कर्तारस्तु तत्र भक्ताः भवन्ति। सम्यक् अस्तु अग्रे पश्यामः अत्र विशेषाः सन्ति इतोपि इति प्रथमावस्थापन्नः विशेषः अस्य उदाहरणसम्बद्धः अस्माकं कृते बोधितः ग्रन्थकारेण। इदानीम् अग्रे कथयति प्रेरणेति मूले पश्यामः। प्रेरणांशत्यागे पश्यति भवः। प्रेरणायाः अंशस्य त्यागे सति इदं वाक्यं भवति किं पश्यति भवः। व्याख्याता कथयति यदा चाक्षुषज्ञानविषयत्वापत्तिरेव दृशेः अर्थः विवक्षितः। एवं खलु न तु तदनुकूलः व्यापारः क्रियाधातुगम्यः प्रेषणांशः तदा पश्यति भवः इति चाक्षुषज्ञानविषयः सम्पद्यते इत्यर्थः। एवं खलु नाम विशिष्टया विवक्षया इदं साध्यते। उक्तं खलु तत्र किं यदा चाक्षुषज्ञानविषयत्वापत्तेः एव आपत्तिरेव दृशेः अर्थः विवक्षितः नाम एवं रीत्या यदा अर्थः विवक्ष्यते कः अर्थः केवलं चाक्षुषज्ञानविषयत्वापत्तिः तावदेव न तु तदनुकूलः व्यापारः। तदनुकूलः व्यापारः नाम क्रियाविशेषः क्रियधातुगम्यः प्रेषणांशः। एवं खलु नाम दर्शनं कारयति इति एतादृशः प्रेषणांशः यदा न विवक्ष्यते प्रेषणांशत्यागे इति उक्तं खलु मूले कथयति तदा पश्यति भवः इत्यस्य चाक्षुषज्ञानविषयः सम्पद्यते इत्यर्थः। पश्यति भवः इत्यस्य अर्थः चाक्षुषज्ञानविषयः सम्पद्यते तावदेव। एतत् सर्वं विवक्षाधीनमिति कथयति अग्रे सौकर्यातिशयविवक्षया अनुकूलव्यापारांशस्य अविवक्षा बोध्या। सौकर्यात् विवक्षया नाम लाघवेन अधिकस्य विषयस्य कथनविवक्षया नाम तत्र सौकर्यम् अनुभवन्ति इति कृत्वा अनुकूलव्यापारांशस्य अविवक्षा अत्र बोध्या इति कथयति। तथा च चाक्षुषज्ञानविषयत्वापत्तेः एव चाक्षुषज्ञानविषयत्वस्य या आपत्तिः तस्याः आपत्तिः नाम प्राप्तिः आपत्तेः एव दृश्यर्थत्वात् तदाश्रयस्य भवस्य कर्तृत्वमेव खलु अतः भवस्य कर्तृत्वमेव आयाति। तदाह विषयो भवति इत्यर्थः इत्युक्तं खलु। कोऽर्थः नाम लक्षणया चाक्षुषज्ञानविषयो भवतीति इत्यर्थः नाम पश्यति भवः इत्यस्य अर्थः कः अन्ततः नाम अत्र लाक्षणिकः अर्थः लक्षणया अर्थः गृह्यते। अत्र भवः न पश्यति भवः दर्शनं न करोति परन्तु भवः चाक्षुषज्ञानविषयः भवति केषां भक्तानां। भवः स्वयमेव चाक्षुषज्ञानविषयः भवति। एवं नाम प्रेरणांशस्य त्यागः प्रेरणांशत्यागे सति इत्थं तत्र
प्रयोगः भवति न पश्यति भवः वस्तुतः अर्थः कः नाम लक्षणया भवः नाम शङ्करः अथवा ईश्वरः चाक्षुषज्ञानविषयो भवति इति तत्र अर्थः उच्यते। एवं खलु अग्रे कथयति न च अत्र भवस्य वस्तुतः दर्शनकर्मणः इह कर्तृत्वात् नाम दर्शनकर्मणः कर्तृत्वं नास्ति कस्य भवस्य कर्तृत्वात् कर्मवत् कर्मणा तुल्यक्रियः इति कर्मत्वात् यगादिकमेव नाम सार्वधातुके यक् इति उच्यते यगादिकमेव स्यान्न तु शबादीति शङ्क्यं नाम पश्यति इत्यत्र यगादिकमेव स्यात् दृश्यते भवः अथवा एवं किमपि नाम यथा कर्मणि प्रयोगः भवति खलु तद्वद् यगादिरेव स्यात् न तु शबादिति शङ्क्यं कुतः कर्मवत् कर्मणा इत्यस्य कर्मस्थभावकेषु कर्मस्थक्रियेषु च प्रवृत्तेः कर्मस्थभावकेषु कर्मस्थक्रियेषु धातुषु इति तत्र योजयन्तु स्वस्य सरलतया अवगमनाय कथयति इति कर्मवत्वात् यगादिकमेव स्यान्न तु शबादिकं शङ्क्यं कर्मवत् कर्मणा इति कर्मस्थभावकेषु कर्मस्थक्रियेषु च प्रवृत्तेः नाम तस्य अत्र प्रवृत्तिः नास्ति कस्य कर्मवत् कर्मणा तुल्यक्रियः सा च प्रवृत्तिः अत्र न भवति इति पूर्वमपि अस्माकं कृते स्पष्टीकृत्य व्याख्यात्रा उक्तमेव कथयति अतः कर्मकर्तर्यपि शबादिकमेव इति भावः अत्र पश्यति भवः इति कर्मकर्ता भवति यथा गतवाक्ये तत्र पश्यन्ति भवं भक्ताः इत्यत्र भवः कर्म वर्तते अधुना अत्र प्रेरणांशत्यागे सः नाम तत् कर्म कर्ता सम्पद्यते पश्यति भवः अर्थः कः तत्र लक्षणया उच्यते लक्षणया चाक्षुषज्ञानविषयः भवति इति अर्थः तत्र गृह्यते एवं खलु अग्रे कथयति ततः इति मूले पश्यन्तु ततः हेतुमण्णिच् कथयति क्रियधातुगम्यं प्रेषणांशं विहाय प्रेषणांशत्यागे इत्युक्तं खलु चाक्षुषज्ञानविषयत्व आपत्तिवृत्तेः दृशेः हेतुमण्णिच् इत्यर्थः हेतुमण्णिच् अत्र भवति कथयति दर्शयन्ति भवं भक्ताः इति तृतीया कक्षा तृतीया अवस्था अस्ति अग्रे चर्चयिष्यते तेषां चतुसॄणामपि अवस्थानां विषये अवस्था अथवा कक्षा इत्यपि शब्दः अत्र व्यवहरिष्यते नाम घट्टद्वयम् अस्माभिः मुख्योदाहरणं प्रति प्राप्तुं पठितं प्रथमः घट्टस्तु पश्यन्ति भवं भक्ताः द्वितीयः घट्टः पश्यति भवः तृतीयः घट्टः पश्यन्ति भवं दर्शयन्ति भवं भक्ताः इति खलु ततः हेतुमण्णिच् इत्यस्य अर्थः पठितः खलु व्याख्यायां क्रियधातुगम्यं प्रेषणांशं विहाय चाक्षुषज्ञानविषयत्वापत्तिवृत्तेः दृशेर्हेतुमण्णिजित्यर्थः दर्शयन्ति भवं भक्ताः इति तत्र कथयति चाक्षुषज्ञानविषयत्वम् आपादयन्ति इति णिजन्तस्य फलितोऽर्थः नाम णिजन्तस्य अत्र फलितः अर्थः वर्तते नाम प्रेरणांशत्यागः कृतः वर्तते नाम णिच् अस्ति अत्र तथापि अत्र णिचः अर्थस्य नाम प्रेरणांशस्य त्यागः अत्र क्रियते तच्च लक्षणया भवति इति अत्र अस्माभिः अवगम्यमानम् अस्ति पश्यामः तदाह पश्यन्ति इत्यर्थः मूले उक्तं खलु दर्शयन्ति भवं भक्ताः इत्यस्य दर्शनं कारयन्ति इति अर्थः न परन्तु पश्यन्ति इत्येव अर्थः वर्तते यथा क्रियधातुगम्यं प्रेषणांशं विहाय तद्विवक्षया विहाय वयम् एतादृशम् अत्र चिन्तनं कुर्वन्तः स्मः यद्यपि कदाचित् आरम्भे एषा व्यवस्था विचित्रा अनुभूयेत श्रोतुं परन्तु अनुपदमग्रे अग्रे सर्वं विवरणं पठित्वा श्रुत्वा वा स्फुटतां यास्यति सम्यक् तदेव अग्रे उक्तं चाक्षुषज्ञानविषयं कुर्वन्ति इत्यर्थः आहत्य
अर्थः तु स एव लब्धः, पश्यन्ति भवं भक्ताः। कोऽर्थः नाम चाक्षुषज्ञानविषयं कुर्वन्ति इत्यर्थः। मूले तदेव खलु उक्तं, तदेव उक्त्वा खलु आरम्भः कृतः अत्र विचारस्यास्य। एवं खलु। ततः पुनरिति मूले उच्यते खलु, पुनः ण्यर्थस्य अविवक्षायां दर्शयते भवः। पुनः अत्र ण्यर्थस्य अविवक्षा एव क्रियते। ततः इदम् उदाहरणं सम्पद्यते, दर्शयते भवः इति। अत्र कथयति अग्रे व्याख्याता, चाक्षुषज्ञानविषयत्वम् आपादयन्ति इत्यर्थके दर्शयन्ति भवं भक्ताः इत्युक्तोदाहरणे अणिजर्थस्य आपादनांशस्य अविवक्षायां प्रकृतसूत्रेण आत्मनेपदे सति दर्शयते भवः इत्युदाहरणमित्यर्थः। मूले उक्तं खलु पुनर्ण्यर्थः इत्युक्तं खलु, तस्य अयमर्थः। पुनः ण्यर्थस्य अविवक्षायां दर्शयते भवः इति। चाक्षुषज्ञानविषयत्वम् आपादयन्ति, तस्य आपादनं कुर्वन्ति, चाक्षुषज्ञानविषयं कुर्वन्ति, एवं खलु इति अर्थः। अग्रे कथयति, अत्र ण्यन्तस्य प्रेरणारहिते अर्थे लक्षणा। एवं खलु णिच्यः वर्तते, तस्य ण्यन्तस्य णिचयस्य अन्ते वर्तते, तस्य प्रेरणारहिते अर्थे लक्षणा भवति। नाम णिच् प्रत्ययः अस्ति परन्तु तस्य अर्थः नास्ति, हेतुमण्यर्थः नाम प्रेरणार्थः अत्र नास्ति, प्रेरणारहितार्थः वर्तते। एवं खलु। अग्रे कथयति, गङ्गायां घोष इत्यत्र टापः इव णिचस्थितिः। एवं खलु। तत्र गङ्गायां घोषः, गङ्गायां घोषः सम्भवति वा? परन्तु तत्र गङ्गातटे घोषः इति लक्षणया खलु उच्यते। नाम तर्हि तत्र पूर्वपक्षः उपस्थाप्यते, गङ्गायां घोष एव न भवति तर्हि नाम अयं प्रयोगः एव न युज्यते असम्भवात्, तर्हि कथं तत्र टाप् स्यात् इति चेत् लक्षणया निर्वाहः क्रियते, लक्षणया एवं विधाः प्रयोगाः भवन्ति, गङ्गातटे घोषः इति अर्थः स्वीक्रियते इति। अग्रे कथयति, चुरादेः आकृतिगणत्वात् स्वार्थिको णिच् इत्यन्ये। चुरादिः तत्र आकृतिगणत्वं भजते, अतः अत्र स्वार्थिक एव णिच् वर्तते, तस्य अन्यः भिन्नः अर्थः नास्ति, अस्य एव अर्थः वर्तते। धातोः एव अर्थे अयं णिच् विहितः वर्तते इति केचन अन्ये कथयन्ति। एवं खलु। तर्हि प्रकृते णिजर्थो न विवक्षितः भवति, अतः चाक्षुषज्ञानविषयत्वरूपव्यापारः भवे अत्र भवति, अतः सः कर्ता अत्र भवति। एवं खलु। अपि च अन्यन्तावस्थायाम् अयमेव भवः कर्म आसीत्, अधुना तस्य कर्तृत्वम् अस्ति। एवं खलु। अग्रे कथयति, इहेति मूले द्रष्टव्यं, यस्य अवस्थाचतुष्टयस्य अथवा कक्षाचतुष्टयस्य विषये मया उच्यमानमासीत्, तद्विषये इदानीम् अग्रे ग्रन्थकारः कथयिष्यति। नाम इतोपि प्रकारान्तरेण उदाहृतम् उदाहरणं स्फुटीकुर्वन्नस्ति। व्याख्याता कथयति, आदौ मूले पश्यामः, मूलपङ्क्तिं पठामः। इह प्रथमतृतीययोः अवस्थयोः द्वितीयचतुर्थ्योश्च तुल्यः अर्थः। चतस्रः अवस्थाः पठिताः खलु अस्माभिः। प्रथमावस्था का, पश्यन्ति भवं भक्ताः। द्वितीयावस्था क्या, द्वितीयावस्था का पठिता, पश्यति भवः। तृतीयावस्था का,
दर्शयन्ति भवं भक्ताः अर्थात् पश्यन्ति इत्यर्थः। चतुर्थी अवस्था पठिता दर्शयते भवः। तर्हि अत्र प्रथमा अपि च तृतीया या वर्तते, प्रथमा का अस्ति पश्यन्ति भवं भक्ताः, तृतीया का अस्ति दर्शयन्ति भवं भक्ताः। अनयोः द्वयोः समानः अर्थः। द्वितीया अवस्था का अस्ति तत्र पश्यति भवः। चतुर्थी अवस्था का अस्ति दर्शयते भवः। इति उभयोः अर्थः समानः अस्ति, अर्थे भेदः नास्ति। सम्यक् अस्तु। अत्र व्याख्यातुः प्रतिपादनमपि पश्यामः। पश्यन्तु, एतादृशे प्रौढे विषये वयं द्विधा अवगन्तुं यत्नं कुर्मः। एकं, कथञ्चिदपि मूलपङ्क्तिं सरलतया अवगन्तुम्, अथवा भावम् अथवा अर्थम् अथवा तस्य अभिप्रायं सरलतया अवगन्तुं यत्नं कुर्मः स्वस्वबुद्धेः स्तरे। अपरं व्याख्यातुः भाषया अपि सकृत् पश्यामः, आम् तेन कथं कथं विचाराः प्रतिपादिताः सन्ति इति। अस्तु, कथयति व्याख्याता, अवस्थापदविशेषात्मक सन्निवेशविशेष नाम अवस्था प्रकृते पदविशेषात्मक अवयवसन्निवेशविशेषः वर्तते। नाम पदविशेषाणाम् अवयवसन्निवेशविशेषः नाम चतुर्षु स्थानेषु अत्र चतुर्धा उदाहरणानि उक्तानि, नाम चत्वारि वाक्यानि इव अस्माभिः दृष्टानि, तेषां सन्निवेशविशेषः अवस्था इत्युच्यते। तत्र कथयति, प्रथमा च तृतीया च प्रथमतृतीये, नाम मूले यदुक्तं प्रथमतृतीययोः तस्य विग्रहं कथयन्नस्ति व्याख्या। तयोः अवस्थयोः इति विग्रहः, एवं खलु। ततः कथयति, सर्वनाम्नो वृत्तिमात्रे पुंवदभावः इति प्रथमाशब्दस्य पुंवदभावः इति प्रथमाशब्दस्य पुंवत्वम् इत्युच्यते, एवं खलु। परन्तु सर्वनाम्नः वृत्तिमात्रे पुंवदभावः इत्युच्यते खलु, प्रथमशब्दस्य सर्वनामत्वं कथम्? एवं खलु, एतद् द्रष्टव्यं। नाम प्रथमशब्दस्य सर्वनामत्वं तदा स्यात् यदि तत्र सर्वादिगणे अस्य अन्तर्भावः स्यात्। सर्वादीनि सर्वनामानि इति खलु उच्यते। तत्र प्रथमशब्दस्तु न दृश्यते, अतः सर्वनाम्नः वृत्तिमात्रपुंवदभावः इति प्रथमशब्दस्य पुंवत्वं यदुच्यमानं वर्तते, तत्र सर्वनामत्वसम्पादनयुक्तिः का स्यात् इति चिन्तनीयम्। बुद्धौ सद्यः न स्फुरति, स्फुरिते सति अवश्यं वदेयम्। अस्तु, अग्रे पश्यामः। नाम प्रथमद्वितीययोः इत्यत्र प्रथमा च द्वितीया च इति यदुक्तं, तर्हि पूर्वं प्रथमा इति यः शब्दः वर्तते तस्य शब्दस्य पुंवदभावः भवति इति भावः, एवं खलु। अग्रे कथयति, पश्यन्ति भवं भक्ताः इति प्रथमावस्था। इदानीं यथा मया अवस्थाः परिगणिताः, मया सामान्येन परिगणिताः, मया परिगणितासु अवस्थासु अथवा कक्ष्यासु दोषः क्वचिदस्ति वा इत्यपि नाम परिष्करणं भविष्यति। कथयति, पश्यन्ति भवं भक्ताः इति प्रथमावस्था। कथयति, पदविशेषसन्दर्भः इति यावत्, नाम अवस्था नाम पदविशेषसन्दर्भः इति पुनः स्पष्टतया कथयन्नस्ति। कथयति, अवस्थैव कक्षा इति व्यवहरिष्यति मूले। नाम अवस्था इत्येतस्य कृते एव कक्षा इति व्यवहारम् अग्रे मूले करिष्यति इति भावः। अग्रे कथयति, कक्षा हि राजधान्यादौ जनविशेषसङ्घातनिवासात्मिका अनन्तरस्थानप्रापिका। नाम कक्षा का भवति? नाम राजधान्यादौ, राजधानी नाम तदेव राज्यस्य मुख्यस्थलविशेषः, जनविशेषसङ्घात नाम जनविशेषाणां सङ्घातस्य नाम समूहस्य निवासात्मिका, अनन्तरस्थानप्रापिका नाम अनन्तरस्थानं प्रति प्रापयति या सा कक्ष्या इत्युच्यते। या च अत्र अवस्था
इत्येतस्य कृते व्यवह्रियमाणा वर्तते। अवस्था च पदविशेषसन्दर्भ इत्युक्तमेव। नाम तदेव चतुर्धा वाक्यैः अत्र विभागः यः कृतः वर्तते इति भावः। अग्रे कथयति तद्यथा रामायणे आपञ्चम्यायाः कक्ष्यायाः नैनं कश्चिद् अवारयत् इत्यादिना रामायणे प्रयोगमपि कथयति। आपञ्चमायाः इति प्रयोगस्तु चिन्तनीयः। आपञ्चम्याः इति कुतः न, यतः डडन्तात् टिल्लक्षणं ङीप् स्यात्, परन्तु कदाचित् काव्यप्रयोगसामर्थ्यात् आर्षप्रयोगसामर्थ्यात् आपञ्चमायाः इति प्रयुक्तं स्यात्, अन्यथा आपञ्चम्याः इति खलु वक्तव्यम्। अस्तु भवतु इति। नाम अवस्था इत्येतस्य कृते कक्ष्या इत्युच्यते। कक्ष्यायाः उदाहरणं रामायणात् प्रदत्तवान् व्याख्याता। भवतु नाम कथयति इदञ्च प्रथमवाक्यं। किं प्रथमवाक्यम् उक्तं खलु मूले, इतः पूर्वमुक्तं खलु तत्र कुतः प्रथमाचरितयोरस्ति पश्यन्ति भवं भक्ताः इति प्रथमावस्था एवमुक्तं खलु पूर्वं। पश्यन्ति भवं भक्ताः तत्र तदर्थमेव कथयन् अस्ति किं, तत्कृते एव कथयन् अस्ति किम्, इदञ्च प्रथमवाक्यम्। अग्रे कथयति प्रेरणांशत्यागे पश्यति भवः इति द्वितीयवाक्यस्य उपपादकं। नाम प्रथमवाक्यं यद् अस्ति तद् द्वितीयवाक्यस्य उपपादकं भवति। नाम द्वितीयपादकवाक्यम् उत्पादयति। अग्रे कथयति चाक्षुषज्ञानविषयत्वापादने, आपादनं नाम सम्पादनम् अथवा आपत्तिः प्राप्तिः इति भावः। चाक्षुषज्ञानविषयत्वापादने दृश्यर्थे प्रेरणांशत्यागस्य प्रेरणाविशिष्टार्थकदृशिघटितप्रथमवाक्याभावे असम्भवात्। द्वितीयं वाक्यमुक्तं खलु, तस्य विषये अयं विशेषः उच्यमानः वर्तते। नाम चाक्षुषज्ञानविषयत्वस्य प्राप्तौ दृश्यर्थे नाम दृशेः अर्थे प्रेरणांशस्य यदा त्यागं कुर्मः तस्य त्यागस्य प्रेरणाविशिष्टार्थकदृशिघटित प्रेरणा विशिष्टार्थक नाम प्रेरणासहितार्थकदृशि धातुः यः वर्तते तद्घटितप्रथमवाक्ये असम्भवः भवति इति भावः। सः अर्थः प्रथमे वाक्ये नोपलभ्यते इति भावः। एवं खलु कथयति प्रेरणांशत्यागे पश्यति भवः इति द्वितीया कक्ष्या तु दर्शनविषयत्व आपत्तिमात्रार्थकात् हेतुमण्णिचि दर्शयन्ति भवं भक्ताः इति तृतीयवाक्यस्य पश्यन्ति भवं भक्ताः इति प्रथमवाक्यसमानार्थकस्य उपपादिका का द्वितीया कक्ष्या। इतः वाक्यमारब्धं खलु, पूर्वं पश्यन्तु, वाक्यारम्भं पश्यन्तु। प्रेरणांशत्यागे पश्यति भवः इति द्वितीया कक्ष्या या वर्तते सा दर्शनविषयत्व आपत्तिमात्रार्थकात् हेतुमण्णिचि दर्शयन्ति भवं भक्ताः इति तृतीयवाक्यस्य पश्यन्ति भवं भक्ताः इति प्रथमवाक्यसमानार्थकस्य उपपादिका भवति। प्रथमतृतीययोः द्वितीयचतुर्थयोः च अर्थसाम्यम् अस्ति इत्युक्तं खलु। कथयति उपपादिका अग्रे च कथयति चाक्षुष कथम् एषा उपपादिका भवति कथयति चाक्षुषज्ञानविषयत्वापादन अनुकूलव्यापारार्थवृत्तेः दृशेः हेतुमण्णिचि चाक्षुषज्ञानविषयत्व आपत्यनुकूलव्यापारान्तरस्यापि प्रवेशापत्तेः इति अत्र विशिष्टया भाषया उभयोः साम्यं नाम कथं भवति प्रथमतृतीययोः द्वितीयचतुर्थयोश्च इत्येतस्मिन् विषये उक्तं। नाम द्वितीया कक्षा तत्र तृतीयवाक्यस्य अपि च तृतीया कक्षा
सा प्रथमवाक्यसमानार्थकस्य उपपादिका कथं भवति इति परम्परया बोध्यमानं वर्तते। आहत्य अभिप्रायः सः एव, नाम प्रथमतृतीययोः द्वितीयचतुर्थ्ययोः वाक्ययोः अथवा प्रथमा या कक्षा, तृतीया या कक्षा, द्वितीया च या कक्षा, पुनः चतुर्थी च या कक्षा इति एतासां कक्ष्याणां मिथः समानः एव अर्थः भवति। नाम प्रथमायाः तृतीयायाः साम्यं भवति, द्वितीयायाः चतुर्थ्याः च साम्यं भवति इति भावः। अग्रे कथयति, तृतीयं वाक्यं तु इदं दर्शयन्तीति ण्यर्थस्य अविवक्षायां दर्शयते भवः इति चतुर्थवाक्यस्य दर्शनविषयो भवतीति द्वितीयवाक्यसमानार्थकस्य ण्यन्तघटितस्य उपपादकम् इति स्पष्टमेव। द्वितीयवाक्यसमानार्थकस्य ण्यन्तघटितस्य उपपादकं भवति इति, एवं खलु? कथयति तथा च, आहत्य नाम एतावता विवरणेन किं लभ्यते तदेव कथयति। तथा च प्रथमतृतीययोः कक्ष्ययोः पश्यन्ति भवं भक्ताः दर्शयन्ति भवं भक्ताः इत्यनयोः, एवं खलु? प्रथमं वाक्यमिदमेव खलु, पश्यन्ति भवं भक्ताः, तृतीयं किं, दर्शयन्ति भवं भक्ताः इत्यनयोः तथा अपि च पश्यन्ति भवः दर्शयते भवः इति द्वितीयचतुर्थ्योः कक्ष्ययोश्च तुल्योऽर्थ इत्यर्थः, समानः अर्थः भवति इति भावः। अग्रे कथयति, तत्र प्रथमद्वितीययोः कक्ष्ययोः दृशेः ण्यन्तत्वाभावादेव तङो न प्रसक्तिः। दृशेः ण्यन्तत्वं नास्ति, अतः तङ् तत्र न भवति इति मत्वा आह। नाम प्रथम अवस्थाद्वये तु तङ् न भवत्येव, अथवा प्रथमकक्ष्याद्वये तु तङ् न भवत्येव, कुतः णिजेव नास्ति, अतः कथयति इति मत्वा आह तत्र तृतीयकक्षायां तङ् इति मूले उक्तं, तत्र तृतीयकक्षायां न तङ्। तृतीया कक्षा का अस्ति, दर्शयन्ति भवं भक्ताः, अत्र तु णिच् अस्ति खलु, अत्र तु णिच् अन्ते अस्ति एव खलु, तर्हि तथापि तङ् नास्ति इति चेत् कुत इत्यतः आह व्याख्याता कथयति कुतः न भवति इति चेत् तत्र कथयति क्रियासाम्येऽपीति, मूले उक्तं खलु, क्रियासाम्ये अपि, एवं खलु? नाम तृतीयायाः प्रथमायाः च कक्षायाः क्रियासाम्यम् अस्ति चेदपि अणौ कर्मकारकस्य अणौ कर्तृत्वाभावात्। नाम अणौ यत् कर्म, अण्यन्तावस्थायां यत् कर्मकारकत्वं भजते तस्य अणौ कर्तृकारकत्वं नास्ति। तृतीयायाः कक्षायाः विषये खलु इदमुच्यमानं वर्तते, एवं खलु? तर्हि तत्र प्रथमा कक्षा का अस्ति, पश्यन्ति भवं भक्ताः, अत्र कर्म कः, कर्मरूपः, कर्मभूतः कः, भवः। कथयति क्रियासाम्येऽपि अणौ कर्मकारकस्य, नाम भवः इति कर्मकारकस्य अणौ कर्तृत्वाभावात्। तर्हि तृतीयावस्था का अस्ति, दर्शयन्ति भवं भक्ताः इति तृतीयावस्था वर्तते खलु, तत्रापि सः भवः कर्मरूपः एव, कर्तृरूपः नास्ति। अतः अत्र आत्मनेपदं न भवति, परस्मैपदमेव भवति, अतः दर्शयन्ति भवं भक्ताः इत्येव द्वितीयावस्था भवति इति भावः। तदेव अग्रे प्रतिपादयति, दर्शयन्ति भवं भक्ताः इति तृतीयकक्ष्यायाः, पश्यन्ति भवं भक्ताः इति प्रथमकक्ष्या समानार्थकतया अणु या क्रिया सैव चेण्यन्तेन उच्येत इत्यंशस्य सत्त्वेपि प्रथमकक्ष्यायाम् अणुकर्मकारकस्य भवस्य दर्शयन्ति भवं भक्ताः इति तृतीयकक्ष्यायाणौ कर्तृत्वाभावात् इत्यर्थः। नाम तत्रापि कर्मत्वमेव वर्तते, कर्तृत्वं तु नास्ति, कर्तृत्वस्य अभावः वर्तते, कर्तृत्वमपि अपेक्षितं खलु, यदा अणेरणौ यत् कर्मणौ चेत् सकृतानाध्याने इति खलु उच्यते। अतः एवं खलु। अग्रे कथयति, एवं चतुर्थकक्ष्योपपादिका तृतीयकक्ष्या एषा प्रत्युदाहरणञ्च इत्युक्तं भवति। नाम एषा वस्तुतः तृतीया कक्षा या वर्तते, या चतुर्थकक्ष्यायाः उपपादिका भवति,
सा प्रत्युदाहरणभूता अपि भवति इत्यपि उक्तम् अत्र भवति इति भावः। एवं खलु। अग्रे कथयति अणौ या क्रिया सैव चेत् ण्यन्तेन उच्येत इत्यंशस्य तु अध्यारोपितप्रेरणपक्षे द्वितीयकक्षायां नत्तङ् इति फलं वक्ष्यते। अणौ या क्रिया सैव चेत् ण्यन्तेन उच्येत इति एतावता अंशः यः वर्तते, नाम सूत्रस्य अयम् अंशः यः ज्ञातः भवति, तत् सूत्रार्थकरणे एव एवम् उक्तं खलु अस्माभिः, तस्य तु फलमग्रे वक्ष्यते। नाम अध्यारोपितप्रेरणपक्षे द्वितीयकक्षायां तङ् न भवति यदा वयम् एवं सूत्रार्थं कुर्मः इति, तत्र एवं रीत्या सूत्रार्थे अस्य दलनिवेशनस्य फलम् अग्रे वक्ष्यते इति कथयति। एवं खलु। अग्रे पश्यामः किमस्ति। चतुर्थकक्ष्या तु प्रकृतसूत्रस्य उदाहरणमित्याह चतुर्थ्यां तु तङ्, तत्तु अस्य सूत्रस्य उदाहरणमेव भवति। चतुर्थ्यां तु तङ् नाम तत्र दर्शयते भवः इति, यत्र तु तङ् भवत्येव इति भावः कथयति। णेरणौ इति प्रकृतसूत्रेण इति शेषः तदेवोपपादयति द्वितीयामादाय इति मूले उक्तं खलु। द्वितीयामादाय क्रियासाम्यात्, एवं खलु। तत्र पश्यति भवः इति द्वितीया कक्षा, दर्शयते भवः इति चतुर्थी च कक्षा। तर्हि किमुक्तं? द्वितीयामादाय क्रियासाम्यात्, उभयत्र क्रियासाम्यम् अस्ति, नाम दर्शनक्रियैव अस्ति इति भावः। अत्र तु स्वार्थिकः णि च अथवा तस्य प्रेरणांशत्यागः कृतः वर्तते इति वा तत्र द्रष्टव्यम्। अग्रे कथयति पश्यति भव इति द्वितीयकक्ष्यायां या चाक्षुषज्ञानविषयत्वापत्तिरूपा क्रिया, नाम तदेव प्रतिपादयन्नस्ति अस्य अर्थं। कस्य? द्वितीयामादाय क्रियासाम्यात् इत्येतस्य वाक्यस्य अर्थः प्रतिपाद्यमानः अस्ति। पुनः पठामि। पश्यति भव इति द्वितीयकक्षायां या चाक्षुषज्ञानविषयत्वापत्तिरूपा क्रिया तस्याः एव दर्शयते भव इति चतुर्थकक्षायां ण्यन्त दृश्यर्थत्वादित्यर्थः। अनेन अणौ या क्रिया सैव चेत् ण्यन्तेन उच्येत इत्यंशः उपपादितः इति भावः। सम्यक्। अग्रे कथयति अथ अणौ यत् कर्मकारकम् णौ सह चेत् कर्ता स्यात् इति अंशम् उपपादयति प्रथमायामिति। प्रथमायां कर्मणोः भव इति इह कर्तृत्वात्, भव किमुक्तं? भवत्येह। तत्र भवत्येह इति नाम तत्र पुस्तके दोषः जातः अस्ति। भवत्येह नास्ति, भवस्य इह। तत्र तकारः यः अस्ति सः सकारत्वेन द्रष्टव्यः। भवस्य इह नाम भव इत्येतस्य इह कर्तृत्वाच्च तदेव व्याख्यातः उपपादयति। पश्यन्ति भवं भक्ताः इति प्रथमकक्षायाम् अण्यन्तदृशिकर्मणः भवस्य, दर्शयते भव इति चतुर्थकक्षायाम् ण्यन्तदृशिकर्तृत्वाच्च इत्यर्थः। एवं खलु। अतः नाम तदेव आहत्य प्रकृते नाम णेरणौ यत्कर्मणौ चेत् सकर्ता नाध्याने। यद्यपि विस्तरेण अस्माभिः ग्रन्थस्य विवरणं पुरस्कृत्य सर्वं दृष्टमपि, इतोपि अहम् अन्ततः सारल्येन कथयामि चेत् सूत्रार्थं पश्यन्तु। ण्यन्ताद् आत्मनेपदं स्यात् णौ स्यात्। अणौ या क्रिया सैव चेर्ण्यन्तेन उच्येत। अणौ यत् कर्मकारकं चेत् सः अणौ कर्ता स्यात् न तु आध्याने। एवं खलु। तर्हि पश्यन्ति भवं भक्ताः इति अण्यन्तावस्थायां वाक्यम्। एवं खलु। ण्यन्तावस्थायां
भवः दर्शयते। तर्हि अण्यन्तावस्थायाम् अत्र अण्यन्तावस्थायां विद्यमानः यत् कर्म तत् कर्म इदानीम् अण्यन्तावस्थायां कर्ता सम्पन्नः वर्तते। अपि च सैव क्रिया, नाम अण्यन्तावस्थायां या क्रिया सैव क्रिया तत्र अण्यन्तावस्थायामपि उच्यमाना वर्तते। एवं खलु? आम्, कथम् अत्र नाम काभिः युक्तिभिः अत्र अण्यन्तावस्था प्राप्ता भवति, तत्र क्रमशः मध्ये त्रयः घट्टाः अथवा चतस्रः अथवा त्रयः अवस्थाः अथवा त्रयः कक्ष्याः आहत्य चतस्रः कक्ष्याः चतस्रः अवस्थाः वा अत्र भवन्ति। अन्तिमा अवस्था अन्तिमा कक्ष्या वा अत्र सूत्रस्य उदाहरणत्वेन स्वीक्रियते इति भावः। समीचीनम् इति यथामति व्याख्यातारमपि स्वीकृत्य प्रकृते मूलेन समन्वयनं भवतु, मूलस्य सरलतया ग्रहणम् अस्माकं भवतु इति यत्नः मया विहितः। इतोपि यदि भवन्तः सर्वानपि व्याख्यायाम् उक्तान् विचारान् सर्वात्मना गृहीतुम् इच्छन्ति तर्हि अवश्यमेव तत्र अस्माभिः तत्र पुनः पुनः पठनीयं, पुनः पुनः चिन्तनं कर्तव्यम्, अन्यः मार्गः तत्र न भवति अवगमनस्य, शास्त्रस्य ग्रहणस्य वा इति एकम् उदाहरणं। तत्र पूर्वमुक्तं खलु, नाम कानि अत्र उदाहरणानि भवन्ति? कर्तृस्थभावकाः धातवः, कर्तृस्थक्रियाः च ये धातवः सन्ति तानि अत्र उदाहरणानि भवन्ति। कर्तृस्थभावकः दृशधातुः अत्र अस्माभिः स्वीकृतः, तस्यापि व्याख्यादिषु तत्र लक्षणानि पठितानि अस्माभिः। एवं खलु? नाम कर्तृस्थः भावः येषां ते कर्तृस्थभावकः, कर्तृस्था क्रिया येषां ते कर्तृस्था क्रिया, भावक्रिययोः ईषद्भेदः तत्र च व्याख्यायाम् इतोपि अस्माभिः लक्षितः, सोऽपि बुद्धौ स्थापनीयः। अपरिस्पन्दनसाधनसाध्यः धात्वर्थः भावः भवति, सपरिस्पन्दनसाधनसाध्यः धात्वर्थः क्रिया भवति। अपरिस्पन्दनसाधनसाध्यः धात्वर्थः भावः यथा दर्शनश्रवणादिः, सपरिस्पन्दनसाधनसाध्यो धात्वर्थः क्रिया यथा पाकादिः इति अस्माभिः पूर्वं पठितम्। अतः अधुना तावत् कर्तृस्थक्रियं धातुं पुरस्कृत्य उदाहरणमग्रे वक्ष्यते, यच्च उदाहरणं मया सरलतया अवगमनं भवतु इत्येतदर्थम् आरम्भे तत्र आरब्धमासीत्, भवतां पुरतः उपस्थापितमासीत्। तर्हि यथा कक्ष्याचतुष्टयस्य प्रतिपादनम् एतावता अस्माभिः दृष्टं, ग्रन्थकारेण कृतं, तादृशमेव प्रतिपादनं वयम् अधुना अग्रिम उदाहरणेपि करिष्यामः। नाम कर्तृस्थक्रियं धातुं पुरस्कृत्यापि वयम् इदानीम् अग्रे अत्र प्रतिपादनं द्रक्ष्यामः। सम्यक् कथयति व्याख्याता, एवम् आरोहयते हस्ति इत्यपि उदाहरणमिति। मूले पश्यन्तु, एवम् आरोहयते हस्ति इत्यपि उदाहरणं भवति इति शेषः, तदस्माभिः तत्र योजनीयं। नाम इदमपि उदाहरणं भवति, नाम कर्तृस्थक्रियं धातुं पुरस्कृत्य एतम् उदाहरणं वयम् अवगच्छेम। अत्रापि चतस्रः कक्ष्याः वर्तन्ते, मूले क्रमशः उच्यमानाः सन्ति। व्याख्यात्रा च ताः चतस्रोऽपि कक्ष्याः परिचायमानाः सन्ति। पश्यामः कथयति, तत्र प्रथमकक्ष्यामाः आरोहन्ति हस्तिनं हस्तिपका इति। एवं खलु मूले उक्तम्, आरोहन्ति हस्तिनं हस्तिपकाः। हस्तिनम् आरोहन्ति नाम हस्तिनः उपरि आरोहणं कुर्वन्ति के? हस्तिपकाः। हस्तिपकाः के भवन्ति इति मया पूर्वं सामान्येन उक्तम्। कथयति, हस्तिनं पान्ति इति हस्तिपाः। ओ, व्याख्याता अपि कथयन् अस्ति। हस्तिनं पान्ति, यथा
तत्र विश्वं पाति इति विश्वपा इति वत् हस्तिनं पान्ति इति हस्तिपाः उपपदसमासो भवति। त एव हस्तिपकाः स्वार्थे कः न स्वार्थे कप्रत्ययद्वारा हस्तिपकाः इति लभ्यते। सम्यक्। अग्रे प्रकृते रुहधातुः कः अर्थः वर्तते तद्विषये अपि च काः अत्र चतस्रः कक्ष्याः भवन्ति, कथम् अत्र उदाहरणं भवति, कथं सूत्रार्थस्य अत्र सङ्गतिः भवति इत्येतत् सर्वमपि अस्माकं कृते बोधयिष्यति अग्रे ग्रन्थकारः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहरतिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तत्र अस्माकं क्रमे आत्मनेपदप्रकरणस्यास्य अयं 19 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।